यस्मरेत पुण्डरीकाक्षबाह्याभ्यन्तरशुचि पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु सार्यक्षो अरिष्टाने मे स्वस्ति नो बृहस्पतिर्दधातु स्वस्तिस्तु विनाशाख्या पुण्यकल्याण विनायकं प्रियाचन्द्रिं संच ब्रुवन्तु नः शान्ति ब्रह्म शान्ति सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः शनि महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। संकल्पः नमस्ते दुतमन्नवहुतो तैघवे नमः बाहुभ्यामुदते नमः जामिषुं गिरिशं तहस्ते बिभर्तवे शिवाङ्गदेतां कुर्माहिषुं श्रीः पुरुषं जगत शिवेन वद गिरिशाच्छा वदामसि यथा नः सर्वं जगदयशृं सुमनाय सत यद्यवोचतरि ॐ नारायणाय नमः ॐ माधवाय नमः यस्मरेत पुण्डरीकाक्षबाह्याभ्यन्तरशुचि पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु सार्यक्षो अरिष्टाने मे स्वस्ति नो बृहस्पतिर्दधातु स्वस्तिस्तु विनाशाख्या पुण्यकल्याण विनायकं प्रियाचन्द्रिं संच ब्रुवन्तु नः शान्ति ब्रह्म शान्ति सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा
शान्तिरेधि जतो यथा शनि वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः संकल्पः नमस्ते दुतमन्नवहुतो तैघवे नमः बाहुभ्यामुदते नमः जामिकुं गिरिशं तहस्ते बिभर्तवे शिवाङ्गदेतां कुर्माहिकुं श्रीः पुरुषं जगतः शिवेन वच गिरिशाच्छा वदामसि यथा नः सर्वं जगदयतुं सुमनाय सता यद्यवोचतति ॐ नारायणाय नमः ॐ माधवाय नमः यस्मरेत् पुण्डरीका शबायाभ्यन्तरशुचि पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु सार्यक्षो अरिष्टाने मे स्वस्ति नो बृहस्पतिर्दधातु स्वस्तिस्तु विनाशाख्या पुण्यकल्याण विनायकं प्रियाचन्द्रिं च ब्रुवन्तु नः शान्ति ब्रह्म शान्ति सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यथा शनि वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः संकल्पः नमस्ते दुतमन्नवहुतो तैघवे नमः बाहुभ्यामुदते नमः जामिकुं गिरिशं तहस्ते बिभर्तवे शिवाङ्गदेतां कुर्माहिकुं श्रीः पुरुषं जगतः शिवेन वच गिरिशाच्छा वदामसि यथा नः सर्वं जगदयतुं सुमनाय सता यद्यवोचतति ॐ नारायणाय नमः ॐ माधवाय नमः यस्मरेत् पुण्डरीका शबायाभ्यन्तरशुचि पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु सार्यक्षो अरिष्टाने मे स्वस्ति नो बृहस्पतिर्दधातु स्वस्तिस्तु विनाशाख्या पुण्यकल्याण विनायकं प्रियाचन्द्रिं च ब्रुवन्तु नः शान्ति ब्रह्म शान्ति सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यथा शनि वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः संकल्पः नमस्ते दुतमन्नवहुतो तैघवे नमः बाहुभ्यामुदते नमः जामिकुं गिरिशं तहस्ते बिभर्तवे शिवाङ्गदेतां कुर्माहिकुं श्रीः पुरुषं जगतः शिवेन वच गिरिशाच्छा वदामसि यथा नः सर्वं जगदयतुं सुमनाय सता यद्यवोचतति ॐ नारायणाय नमः ॐ माधवाय नमः यस्मरेत् पुण्डरीका शबायाभ्यन्तरशुचि पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु सार्यक्षो अरिष्टाने मे स्वस्ति नो बृहस्पतिर्दधातु स्वस्तिस्तु विनाशाख्या पुण्यकल्याण विनायकं प्रियाचन्द्रिं च ब्रुवन्तु नः शान्ति ब्रह्म शान्ति सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यथा शनि वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः संकल्पः
नमस्ते दुतमन्नवहुतो तैघवे नमः बाहुभ्यामुदते नमः जामिषुं गिरिशं तहस्ते बिभर्तवे शिवाङ्गदेतां कुर्माहि गुंसीः पुरुषं जगता शिवेन वच गिरिशाच्छा वदामसि यथा नः सर्वमि जगदयतुं सुमनाय सता यद्यवोचतरि ॐ नारायणाय नमः ॐ माधवाय नमः यस्मरेत् पुण्डरीकाक्षबाह्याभ्यन्तरशुचि पुण्डरीकाक्षः पुनातु भूपयो दिव्यन्तरिक्षे पयोदा पयस्वतीः प्रदिशः शन्तु मह्यम् अब्रो अकारिखं जिषोरशशबारं नस्य धाम अनुभधमावहमादयस ॐ दुभ्याय चानन्याय च प्रसूवरीः अश्वायि वसदित्वरीर्विरुधः पारैषवः दुर्वाङ्कुरान् समर्पयामि काशीश्वेश्वर साम्ब सदाशिवाय नमः परिबाधमानः हस्तघ्नो विश्वान् पुमान् कुशं परिपातु विश्वतः भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानि नमः पार्वती पतये हर हर महादेव शमिन्दातां पुनर्ब्रह्माणो वसुले धजनये पयो दिव्यन्तरिक्षे पयोदा पयस्वतीः प्रदिशः शन्तु मह्यम् अब्रो अकारिखं जिषोरशशबारं नस्य धाम अनुभधमावहमादयस ॐ दुभ्याय चानन्याय च प्रसूवरीः अश्वायि वसदित्वरीर्विरुधः पारैषवः दुर्वाङ्कुरान् समर्पयामि काशीश्वेश्वर साम्ब सदाशिवाय नमः परिबाधमानः हस्तघ्नो विश्वान् पुमान् कुशं परिपातु विश्वतः भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानि नमः पार्वती पतये हर हर महादेव शमिन्दातां पुनर्ब्रह्माणो वसुले धजनये भूपयो दिव्यन्तरिक्षे पयोदा पयस्वतीः प्रदिशः शन्तु मह्यम् अब्रो अकारिखं जिषोरशशबारं नस्य धाम अनुभधमावहमादयस ॐ दुभ्याय चानन्याय च प्रसूवरीः अश्वायि वसदित्वरीर्विरुधः पारैषवः दुर्वाङ्कुरान् समर्पयामि काशीश्वेश्वर साम्ब सदाशिवाय नमः परिबाधमानः हस्तघ्नो विश्वान् पुमान् कुशं परिपातु विश्वतः भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानि नमः पार्वती पतये हर हर महादेव शमिन्दातां पुनर्ब्रह्माणो वसुले धजनये भूपयो दिव्यन्तरिक्षे पयोदा पयस्वतीः प्रदिशः शन्तु मह्यम् अब्रो अकारिखं जिषोरशशबारं नस्य धाम अनुभधमावहमादयस ॐ दुभ्याय चानन्याय च प्रसूवरीः अश्वायि वसदित्वरीर्विरुधः पारैषवः दुर्वाङ्कुरान् समर्पयामि काशीश्वेश्वर
विश्वेश्वर साम्ब सदाशिवाय नमः। परिबाधमानहस्तघ्नो विश्वान् पुमान् कुशं परिपातु विश्वतः। सदा वसन्तं हृदयारविन्दे भवं भवानी। नमः पार्वती पतये हर हर महादेव। शमिन्दादाम्बो नरब्रह्माणो वासुदेवजनये। पयो खदीपयो दिव्यन्तरिक्षे पयोधा पयस्वतीः प्रदिशः शन्तु मह्यम् अब्रो अकारिखं जिषोरशशबारं नस्य धाम अनुभधमावहमादयस दुभ्याय चानन्याय च प्रसूवरीः अश्वारिव सदित्वरीर्वीरुरः पारैषवः। दुर्वाङ्कुरान् समर्पयामि काशीश्वेश्वर साम्ब सदाशिवाय नमः। परिबाधमानहस्तघ्नो विश्वान् पुमान् कुशं परिपातु विश्वतः। सदा वसन्तं हृदयारविन्दे भवं भवानी। नमः पार्वती पतये हर हर महादेव। शमिन्दादाम्बो नरब्रह्माणो वासुदेवजनये। भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति। भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति। भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति। भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति। भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति। भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति। भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति। भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति। भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति। भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति। भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति।
भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति स्मरेत पुंडरीकाक्षबाह्याभ्यंतर शुचि पुंडरीकाक्ष पुनातु पुंडरीकाक्ष पुनातु सार्यक्षो अरिष्टनेमि स्वस्ति नो बृहस्पति दधातु स्वस्तिस्तु विनाशाख्या पुण्यकल्याण विनायकं प्रियाचंदी संच ब्रुवन्तु नः शांति ब्रह्म शांति सर्वज्ञ शांति शांतिरेव शांति सामा शांतिरेधि जतो यथा शनि महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः संकल्पः नमस्ते दुतमन्नवहुतो तैघवे नमः बाहुभ्यामुदते नमः जामिकुं गिरिशं तहस्ते बिभर्तवे शिवाङ्गदेतां कुर्माहि गुंसीः पुरुषं जगतः शिवेन भज गिरिशाच्छा वदामसि यथा नः सर्वं जगत् खरीगुपयो दिव्यन्तरिक्षे पयोधा पयस्वतीः प्रदिशः शन्तु मह्यम् अब्रो अकारिखं दिशो रशशबारं नस्य धाम अनुभधमावहमादयस दुभ्याय चानन्याय च प्रसूवरीः अश्वायि वसदित्वरीर्वीरुरः पारैषवः दुर्वाङ्कुरान् समर्पयामि काशीश्वेश्वर साम्ब सदाशिवाय नमः परिबाधमानः हस्तघ्नो विश्वान् पुमान् कुशं परिपातु विश्वतः सदा वसन्तं हृदयारविन्दे भवं भवानी नमः पार्वती पतये हर हर महादेव शामिन्दातां पुनर्ब्रह्माणो भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति
भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति भ्यो भागं भाग देवेभ्यो मे देवेभ्यो विदेवेभ्यो देवेभ्यो विदधाति ददाति विदेवेभ्यो देवेभ्यो विदधाति पुरुषः पुरुषः सदायुर्भवति भवति सदायु पुरुषः सदायु पुरुषः पुरुषः सदायु सदायु पुरुषः सतेन्द्रियः सतेन्द्रियः पुरुषः सदायु सदायु पुरुषः सतेन्द्रियः पुरुष सदा आयुः पुरुषः सतेन्द्रियः सतेन्द्रियः पुरुषः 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 सदायुर्भवति भवति सदायु पुरुषः सदायु पुरुषः पुरुषः सदायु सदायु पुरुषः सतेन्द्रियः सतेन्द्रियः पुरुषः सदायु सदायु पुरुषः सतेन्द्रियः पुरुष सदा आयुः पुरुषः सतेन्द्रियः सतेन्द्रियः पुरुषः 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 सदायुर्भवति भवति सदायु पुरुषः सदायु पुरुषः पुरुषः सदायु सदायु पुरुषः सतेन्द्रियः सतेन्द्रियः पुरुषः सदायु सदायु पुरुषः सतेन्द्रियः पुरुष सदा आयुः पुरुषः सतेन्द्रियः सतेन्द्रियः पुरुषः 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 सदायुर्भवति भवति सदायु पुरुषः सदायु पुरुषः पुरुषः सदायु सदायु पुरुषः सतेन्द्रियः सतेन्द्रियः पुरुषः सदायु सदायु पुरुषः सतेन्द्रियः पुरुष सदा आयुः पुरुषः सतेन्द्रियः सतेन्द्रियः पुरुषः पुरुषः
पुरुष पुरुष शतायुर्भवति भवति शतायु पुरुषः शताय पुरुष पुरुष शतायु शतायु पुरुष शतेन्द्रिय शतेन्द्रिय पुरुष शतायु शतायु पुरुष शतेन्द्रियः पुरुष शतायो पुरुष शतेन्द्रिय शतेन्द्रिय पुरुष पुरुष